राम राम नमः सर्वेभ्यः स्वागतम वेलकम टू क्लास 13 ऑफ भागवत भाव गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो. We began Prahlada Stuti last time. We will continue with the same Stuti chanting from Shloka number 12. Mahati, you can repeat. Tasmadaham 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 Vigata Viklavaha Vigata Viklavaha Vigata Viklavaha Ishvarasya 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 Sarvatmana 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 Mahigrinami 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 Yathamanisham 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 Nicho Jaya Nicho Jaya Nicho Jaya Guna Visargam Guna Visargam Guna Visargam Anupravishtaha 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 Puyetaye nahi Puyetaye nahi Puyetaye nahi Pumane Puman Puman Anuvarnitena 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 Tasmadaham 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 Vigata Viklava Ishvarasya Vigata Viklava Ishvarasya Vigata Viklava Ishvarasya Sarvatmana Mahigrinami Sarvatmana Mahigrinami Sarvatmana Mahigrinami Yathamanisham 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 Nicho Jaya Nicho Jaya Nicho Jaya Guna Visargamanupravishtaha Guna Visargamanupravishtaha Guna Visargamanupravishtaha Puyetaye nahi Puyetaye nahi Puyetaye nahi Pumananu-varnitena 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 Tasmadaham Vigata Viklava Ishvarasya Tasmadaham Vigata Viklava Ishvarasya Tasmadaham Vigata Viklava Ishvarasya Sarvatmana Mahigrinami Yathamanisham Sarvatmana Mahigrinami Yathamanisham Sarvatmana Mahigrinami Yathamanisham Nicho Jaya Guna Visargamanupravishtaha Nicho Jaya Guna Visargamanupravishtaha Nicho Jaya Guna Visargamanupravishtaha Puyetaye nahi pumananu-varnitena Puyetaye nahi pumananu-varnitena Puyetaye nahi pumananu-varnitena Whole shloka. Tasmadaham Vigata Viklava Ishvarasya Sarvatmana Mahigrinami Yathamanisham
नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन. Good. Continue. Next verse. सर्वे ह्यमी सर्वे ह्यमी सर्वे ह्यमी विधिकराः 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 तव सत्त्वधाम्नः तव सत्त्वधाम्नः तव सत्त्वधाम्नः ब्रह्मादयः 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 वयमिवेश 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 न चोद्विजन्तः न चोद्विजन्तः न चोद्विजन्तः क्षेमाय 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 भूतये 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 उतात्मसुखाय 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 चास्य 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 विक्रीडितम् विक्रीडितं विक्रीडितं भगवतः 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 रुचिरावतारैः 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 सर्वे ह्यमी विधिकराः सर्वे ह्यमी विधिकराः सर्वे ह्यमी विधिकराः तव सत्त्वधाम्नः तव सत्त्वधाम्नः तव सत्त्वधाम्नः ब्रह्मादयो वयम् ब्रह्मादयो वयम् ब्रह्मादयो वयम् इवेश न चोद्विजन्तः इवेश न चोद्विजन्तः इवेश न चोद्विजन्तः क्षेमाय भूतये क्षेमाय भूतये क्षेमाय भूतये उतात्मसुखाय चास्य उतात्मसुखाय चास्य उतात्मसुखाय चास्य विक्रीडितं भगवतः विक्रीडितं भगवतः विक्रीडितं भगवतः रुचिरावतारैः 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 सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नः सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नः सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नः ब्रह्मादयो वयमिवेश न चोद्विजन्तः ब्रह्मादयो वयमिवेश न चोद्विजन्तः ब्रह्मादयो वयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य क्षेमाय भूतय उतात्मसुखाय चास्य क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः विक्रीडितं भगवतो रुचिरावतारैः विक्रीडितं भगवतो रुचिरावतारैः सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नः ब्रह्मादयो
भयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः. Good. Samhita, next verse. Tadyaccha manyumasurascha hatastvayadya modeta sadhurapi vrishchika sarpahatya lokascha nirvritimitaha pratiyanti sarve रूपं नृसिंह विभयाय जनाः स्मरन्ति तद्यच्छमन्युम् असुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निर्वृतिम् इताः प्रतियन्ति सर्वे रूपं नृसिंह विभयाय जनाः स्मरन्ति तद्यच्छमन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निर्वृतिमिताः प्रतियन्ति सर्वे रूपं नृसिंह विभयाय जनाः स्मरन्ति तद्यच्छमन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निर्वृतिमिताः प्रतियन्ति सर्वे
रूपं नृसिंहविभयाय जनाः स्मरन्ति One more. Next one. नाहं बिभेमि नाहं बिभेमि नाहं बिभेमि अजित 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 तेति भयानकास्य तेति भयानकास्य तेति भयानकास्य जिह्वार्कनेत्र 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 भ्रुकुटी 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 रभसोग्रदंष्ट्रात् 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 आन्त्रस्रजः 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 क्षतजकेसर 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 शङ्कुकर्णात् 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 निर्ह्रादभीत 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 दिगिभात् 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 अरिभित् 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 नखाग्रात् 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 नाहं बिभेम्यजित नाहं बिभेम्यजित नाहं बिभेम्यजित तेति भयानकास्य तेति भयानकास्य तेति भयानकास्य जिह्वार्कनेत्र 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 भ्रुकुटीरभस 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 उग्रदंष्ट्रात् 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 आन्त्रस्रजः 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 क्षतजकेसरशङ्कुकर्णात् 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 निर्ह्रादभीत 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 दिगिभात् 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 अरिभिन्नखाग्रात् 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 नाहं बिभेम्यजित तेति भयानकास्य नाहं बिभेम्यजित तेति भयानकास्य नाहं बिभेम्यजित तेति भयानकास्य तेति भयानकास्य जिह्वार्कनेत्र तेति भयानकास्य जिह्वार्कनेत्र तेति भयानकास्य जिह्वार्कनेत्र जिह्वार्कनेत्र भ्रुकुटीरभसोग्रदंष्ट्रात् जिह्वार्कनेत्र भ्रुकुटीरभसोग्रदंष्ट्रात् जिह्वार्कनेत्र भ्रुकुटीरभसोग्रदंष्ट्रात् नाहं बिभेम्यजित तेति भयानकास्य जिह्वार्कनेत्र भ्रुकुटीरभसोग्रदंष्ट्रात्
नाहं बिभेम्यजिततेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसो ग्रदंष्ट्रात् नाहं बिभेम्यजिततेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसो ग्रदंष्ट्रात् आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णात् आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णात् आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णात् निर्ह्रादभीतदिगिभात् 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 अरिभिन्नखाग्रात् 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 निर्ह्रादभीतदिगिभादरिभिन्नखाग्रात् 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 All verse. नाहं बिभेम्यजितत्तेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसोऽग्रदंष्ट्रात् आन्त्रस्रजः कर्णान् Karnat, you can stop. Karnat. Antra. आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णात् निर्ह्रादभीतदिगिभादरिभिन्नखाग्रात् Good, very good. So there are some tongue twisters in this verse. Nevertheless, that comma in the third line, some of you might be thinking why there is a comma in the third line. That is not a printing error or anything. That comma is there to show that we have to completely pronounce the visarga there. You cannot say antrasraja kshataga. You cannot say that. When visarga is followed by kshakara, then we have to say that kshakara completely, and hence we have the comma there. So do not worry about that. I'll change this also, so that it is easy. Kshataja kesara shankukarnat nirhradabhita digibhad aribhin nakhagrat. Okay. Next verse, Saumya. Trastosmyaham. त्रस्तोऽस्म्यहम् Kripana कृपणवत्सल Dussahogra दुस्सहोग्र Samsara Chakra संसारचक्र Kadanat कदनात् Grasatam Pranitaha ग्रसतां प्रणीतः Baddhasvakarmabhihi बद्धस्वकर्मभिः Ushattama उषत्तम Tengrimulam तेङ्घ्रिमूलं Pritopavargasharanam प्रीतोपवर्गशरणं Hvayase Kadanu वयसे कदानु Trastosmyaham त्रस्तोऽस्म्यहम् Kripana Vatsala Dussahogra
कृपणवत्सलदुस्सहोग्र कृपणवत्सलदुस्सहोग्र संसारचक्रकदनात् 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 ग्रसतां प्रणीतः ग्रसतां प्रणीतः ग्रसतां प्रणीतः बद्धस्वकर्मभिः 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 उषत्तमतेऽङ्घ्रिमूलम् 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 प्रीतोपवर्गशरणम् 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 ह्वयसे कदानु ह्वयसे कदानु ह्वयसे कदानु त्रस्तोऽस्म्यहं कृपणवत्सल त्रस्तोऽस्म्यहं कृपणवत्सल त्रस्तोऽस्म्यहं कृपणवत्सल दुःसहोग्रसंसारचक्रकदनात् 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 ग्रसतां प्रणीतः ग्रसतां प्रणीतः ग्रसतां प्रणीतः त्रस्तोऽस्म्यहं कृपणवत्सल दुःसहोग्रसंसारचक्रकदनाद्ग्रसतां प्रणीतः त्रस्तोऽस्म्यहं कृपणवत्सल दुःसहोग्रसंसारचक्रकदनाद्ग्रसतां प्रणीतः त्रस्तोऽस्म्यहं कृपणवत्सल दुःसहोग्रसंसारचक्रकदनाद्ग्रसतां प्रणीतः बद्धस्वकर्मभिरुषत्तमतेऽङ्घ्रिमूलम् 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 प्रीतोपवर्गशरणं ह्वयसे कदानु प्रीतोपवर्गशरणं ह्वयसे कदानु प्रीतोपवर्गशरणं ह्वयसे कदानु त्रस्तोऽस्म्यहं कृपणवत्सल दुःसहोग्रसंसारचक्रकदनाद्ग्रसतां प्रणीतः बद्धस्वकर्मभिरुषत्तमतेऽङ्घ्रिमूलम् प्रीतोपवर्गशरणं ह्वयसे कदानु Good. I will, so these are today's shlokas. We have 5 shlokas. I will recite all the 9 shlokas. I think last class we did 4 and today 5. I will recite all those 9 and then we will move on to contemplation. प्रह्लाद उवाच ब्रह्मादयः सुरगणामुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसां प्रवाहीः नाराधितुं पुरुगुणैरधुनापि पिप्रुः किन्तोष्टुमर्हति समे हरिरुग्रजातेः मन्ये धनाभिजनरूपतपश्रुतौजस्तेजः प्रभावबलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसः भक्त्या तुतोष भगवान् गजयूथपाय
विप्राद्विषड्गुणयुतादरविन्दनाभपादारविन्दविमुखाच्छ्वपचं वरिष्ठं मन्ये तदर्पितमनो वचने हितार्थप्राणं पुनाति सकुलं न तु भूरिमानः नैवात्मनः प्रभुरयन्निजलाभपूर्णः मानञ्जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानं तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तस्मादहं विगतविक्लव ईश्वरस्य सर्वात्मना महि गृह्णामि यथा मनीषं नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नः ब्रह्मादयो वयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः तद्यच्छमन्युमसुरश्च हतस्त्वयाद्य मोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निर्वृतिमिताः प्रतीयन्ति सर्वे रूपं नृसिंहविभयाय जनाः स्मरन्ति नाहं बिभेम्यजिततेति भयानकास्य जिह्वार्कनेत्रभ्रुकुटीरभसोऽग्रदंष्ट्रात् आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णात् निर्ह्रादभीतदिगिभादरिभिन्नखाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सलदुस्सहोऽग्रसंसारचक्रकदनाद्ग्रसतां प्रणीतः बद्धस्वकर्मभिरुषत्तमतेऽङ्घ्रिमूलं प्रीतोपवर्गशरणं ह्वयसे कदा नु